अथ श्रीविष्णुसहस्रनाम स्तोत्रम्। ॐ श्रीपरमात्मने नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ॐ अथ सकलसौभाग्यदायकं श्रीविष्णुसहस्रनाम स्तोत्रम्। हरिः ओम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्यद्विरतवक्त्राद्याः पारिषद्याः परः सतं विघ्नं निघ्नन्ति सततं विश्वकसेनं तमाश्रये। व्यासं वसिष्ठनप्तारं सकृतेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे शर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभुविष्णवे। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभुविष्णवे। ॐ नमो विष्णवे प्रभुविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवावनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिष्टप्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नामसहस्रं मे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो अनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशोद्भवो बीजं चक्रुर्देवकीनन्दनः कृशामाहृदयं तस्य शान्त्यर्थे विनियोज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभुविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। श्रीवेदव्यास उवाच ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः। श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरितिबीजं देवकीनन्दनः सृष्टेत शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः। शङ्खभृन्नन्दकी चक्रीतिकीलकं शारङ्घन्मागदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिशामाशामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः कार इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम स्तोत्रपाठे विनियोगः। अथ न्यासः ॐ शिरसि वेदव्यासऋषये नमः मुखे अनुष्टुप्छन्दसे नमः हृदि श्रीकृष्णपरमात्मदेवतायै नमः गुह्ये अमृतांशोद्भवो भानुरितिबीजाय नमः पादयोर्देवकीनन्दनः सृष्टेत शक्तये नमः सर्वाङ्गे शङ्खवृन्नन्दके चक्रेतकीलकाय नमः करसम्पुटे मम श्रीकृष्णप्रीत्यर्थे पाठे विनियोगः। अथ करन्यासः ॐ विश्वं विष्णुर्वषट्कार इत्यङ्गुष्ठाभ्यां नमः अमृतांशोद्भवो भानुरितर्जनीभ्यां नमः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मेति मध्यमाभ्यां नमः सुवर्णबिन्दुरक्षोभ्य इत्य अनामिकाभ्यां नमः निमिषो निमिषस्त्रग्वेदिकनिष्ठिकाभ्यां नमः रथाङ्गपाणिरक्षोभ्येति करतलकरपृष्ठाभ्यां नमः। अथ षडङ्गन्यासः ॐ विश्वं विष्णुर्वषट्कार इति हृदयाय नमः अमृतांशोद्भवो भानुरिति शीर्षे स्वाहा
ब्रह्मण्यो ब्रह्मकृद्ब्रह्मेति शिखायुषट सुवर्णबिन्दुरक्षोभि इति कवचायहुं निमिषो निमिषस्त्रग्वेति नेतत्रायुषट रथाङ्गपाणिरक्षोभि इत्यस्त्राय फट शुभ्रतः सुमुखा सूक्ष्मेति ज्ञानाय हृदयाय नमः सहस्रमूर्धा विश्वात्मेत ऐश्वराय शीर्षे स्वाहा सहस्रार्थे सप्तजिह्वेदशक्तये शिखायुव खट त्रिशामाशामकः सामेति बलाय कवचायहुं रथाङ्गपाणिरक्षोभि इति तेजसे नेतत्रायव खट शारङ्गधन्वा गदाधर इति वीर्याय अस्त्राय फट ऋतोः सुदर्शनः काल इति भूर्भुवस्वरोमिति दिग्बन्धः अथ ध्यानम् क्षीरोदन्मत्प्रदेशे शुचिमणिविलसत्सैकतैर्मौक्तिकानां मालागत्तस्तनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरुदभ्रैरुपरि विरचितैर्मुक्तबीजूसवर्षैः आनन्दीनः पुनीयादरनलिनगदाशङ्खपाणिरमुकुन्दः भूः पादौ यस्य नाभिर्वियते सुरनिलश्चन्द्रसूर्यो च नेत्रे कर्णावासः शिरोद्योर्मुखमिपदहनो यस्य वास्तेयमब्धिः अन्तःस्थं यस्य विश्वं सुरनरखगो भोगगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुवेशं नमामि ॐ नमो भगवते वासुदेवाय ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगभृत्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभुविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं शहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदस्यामायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणीशक्तिभामाभ्यां सहितं कृष्णमाश्रये हरिः ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभो भूत्कृद्भूद्भृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगिविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः शर्वः सर्वः शिवस्थाणुर्भूतादिर्निधिरव्यजः शम्भवो भावनो हर्ता प्रभुः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेशः पद्मनाभो मनप्रभो विश्वकर्मा मनुस्तष्टस्थविष्ठास्थविरो ध्रुवा अग्राह्या शाश्वतः कृष्णो लोहिताक्षा प्रतर्दनः प्रभोतस्त्रिकगुब्धामपि पित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वे मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः आहा संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धीशरवादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिस्तृतः वसुर्वशमनाः सत्यः शमात्मा संवितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः सुचिस्रवाः अमृतः सासुतस्थाणुर्वरारोहो महातपाः शर्वगः शर्वविद्वानुर्विश्वकसेनो जनार्दनः वेदो वेदविद्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षाकृताकृतः चतुरात्मा चतुर्विभश्चतुर्दृष्टश्चतुर्भुजः भ्राजष्णुर्भोजनं भोक्ता सहिष्णुर्न जगदादिजः अनघो बीजयोजेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रान्तुरमोघः शुचिदुर्जितः अतीन्द्रः शङ्ग्रः सर्गो धृतात्मा नियमो यमः वैद्यो वेद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् मेयात्मा महाधृतः महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः गोविन्दो गोविदाम्पतिः मरीदिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्शृङ्घः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मासुरारिः गुरुर्गुरुतमो धामस्तत्यः सत्यपराक्रमः निमिषो निमिषस्त्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो वृत्तात्मा संवृतः सम्प्रमर्दनः अहा संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः
असंख्येयो प्रमेयात्मा विशिष्टा सृष्टिकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपरभा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः शुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः सिपिविष्टा प्रकाशनः ओजस्तेजोद्युतधरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्राशुरभास्करद्युतिः अमृतांशोद्भवो भानुसतिमिन्धुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवना पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदा प्रभुः युगादिकृतयुगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित इष्टो विशिष्टः शिष्टेष्टः शिखण्डे नहुसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुरमहीधरः अच्युतः प्रतिथः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानं प्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्धधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः सूरः सौरिरुचनेश्वरः अनुकूलः तावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत महार्धर्यद्धो वृद्धात्मा महाक्षो गरुणध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः शर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदराशः महीधरो महावागो वेगवानमिताशनः उद्भवाक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुभः विवसायो विवस्थानः संस्थानस्थानदो ध्रुवः परर्धी परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवावृतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः काला परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणो प्रमाणं बीजमव्ययम् अर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमिरनक्षत्री क्षमाक्षामाशमीहनः यज्ञ इद्यो महेज्यश्च क्रतुः शत्रुं शतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं शुभ्रतः सुमुखः सूक्ष्मशुकुशः सुखदा सुहिता मनोहरो जितक्रोधो वीरबाहुर्विदारणः श्वापनः स्वसो व्यापैनैकात्मा नैककर्मकृता वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्धर्मकृद्धर्मी सततक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरो उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरदक्षिणः सोमपोमृत्वः सोमः पुरजित्पुरुषोत्तमः विनयोजयः सत्यसन्धो दाशारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरदन्तात्मा महोदधिसयोऽन्तकः अजो महारः स्वाभाव्योजता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्मृतसाध्यक्षो महासिंहः कृतान्वित महावराहो गोविन्दः श्रुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रुगदाधरः वेदाः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोचितः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दीवनमालीहरायुधः आदित्यो ज्योतिरादित्या सहि शृण्गतिसत्तमः क्षुधन्वाखण्डपरशुर्दारुणो द्रिविणप्रदः दिविष्पृक्षर्वदृग्व्यासो वाचस्पतिर्यो निजः त्रिशामः सामगः सामनिर्माणं भीषजं भिषक सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणं शुभाङ्गा शान्तिदः सृष्टा कुमुदः कुवलेशजः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ताक्षेमगच्छभः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेया श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गः सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्भिषोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालिनेव निहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपाला कामीकान्तः कृतागमः अनिर्देशवपुरविष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरघः महाकर्तुर्महायज्ञा महायज्ञो महाहविः स्तभ्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोदारणं प्रियः पूर्णः पूरिता पुण्यः पुण्यकीर्तननामजः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः षद्गतिः सत्कृतिः सत्ता सद्भूतिः षत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासा सुजामुनः भूतावासो वासुदेवः सर्वासु निर्योनिलः दर्पः दर्पदो धृत्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्
अनेकमूर्तिरव्यक्तः सतमूर्तिशताननः एकोनैकः सवहकः किं यततत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घटाशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृग श्रुमेधा मेधुजोधन्यः सत्यमेधाधराधरः तेजो वृषोदिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदिविदेकपात् क्षमावर्तो निवृत्तात्मा दुरजयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहः शुभाङ्गो लोकशारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्धो रत्नाभासुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविद्ययी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाहृतो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोनिलः अमृतासो मृतवपुः सर्वज्ञः सर्वतोमुखः शुलभः शुभ्रतः सिद्धः शत्रुजक्षत्रुतापनः न्यग्रोधोदुम्बरो स्वत्थश्चाणोरान्द्रिनिषूदनः सहस्रार्ची सप्तजिह्वा सप्तैधाः सप्तवाहनः अमूर्तिरनघोचिन्तो भयकृद्भजनासनः अनुनबृहत्कृतः स्थूलो गुणभिर्निर्गुणो महान् अधृतः सुधृतः श्वास्यः पाक्वंशो वंशवर्धनः भारभृत्कथितो योगी योगी सहस्रवकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्तवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्हूरः प्रियकीर्तिवर्धनः विहाय सगतिर्ज्योतिर्सुरचिर्हुतभिग्विभो रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुपदो नैकजोग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातन्तमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रम्युर्जितसाचनः शब्दादिगः शब्दशः शिचिरा सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विदवत्तमो बीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरस्रोगभीरात्मा विदुषो व्याधिशो दिशः अनादिर्भूर्भुः लक्ष्मीः सुवीरो रुचिराङ्गदः जन्नो जन्म जन्मादिर्भीमो भीमबलाक्रमः आधारिनिर्योधाता पुष्पः सा प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणमापणः प्रमाणं प्राणनिर्यः प्राणभित्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजनातिगः भूर्भुवः स्वस्तिरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञान्तकृतयज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः सुजञ्जातो वैखानः सामगाजनः देवकीनन्दनः सृष्टाक्षरीषा पापनाशनः शङ्खभृन्नन्दकी चक्रीषारङ्गनमागदाधरः तथाङ्गपाणिरक्षोभ्यः शरवप्रहरणायुधा ॐ नम इति वन्मालिकदेशारङ्गी शङ्खे चक्रे च नन्दके श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति भीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां शेषेण प्रकीर्तितं या इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्मम् अर्थार्थे चार्धमवाप्नुयात् कामानवाप्नुयात् कामे प्रजार्थे प्राप्नुयात् प्रजां भक्तिमान्यः तदोत्थाय शुचिस्तत्कृतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यथा प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यमनुत्तमं नाभयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दते भवत्यरोगोदितमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्थो मुच्येतापन्न आपदः दुर्गान्यतितरत्यासु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधि भयं नैवोपजायते इमं स्तवमधीजानः श्रद्धा भक्तिसमन्वितः युज्येतात्मा सुखक्षान्ते श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः च चन्द्रार्कनक्षत्राकं दिशो भूर्महोदधीः वासुदेवस्य वीर्येण विधृतानि महात्मनः शशुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वसे वर्तते तं कृष्णस्य सचाचरम् इन्द्रियाणि मनोबुद्धिशत्वं तेजोबलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्याः शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक्
भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्यजः इममस्तमं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद् इक्षेत पुरुषः श्रेयः प्राप्तुं सुखानि सा विश्वेशरमजं देवं जगतः प्रभुमव्यजं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवम् ॐ नम इति अर्जुन उवाच पद्मपत्रविशालाक्षा पद्मनाभशुरोत्तमा भक्तानाम् अनुरक्तानां त्राता भवजनार्दनात् श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डवा सोऽहमेकेन श्लोकेन स्तुत एव न संशयः ॐ नम इति व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ते ॐ नम इति पार्वत्यो उवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम नाम वरानन ॐ नम इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः ॐ नम इति ॐ तत्सदिति श्रीमहाभारते शतसाहस्र्यां संहितायां वैयासिक्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रं सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोर्भूतिर्ध्रुवा नेतिर्मतिर्मम श्रीभगवान् उवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ताविषण्णाः शिथिलाश्च भीता घोरेषु चाव्याधिषु वर्तमानाः सङ्कीर्तिनारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। यत् श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रं सुसम्पन्नं हरिः ओं तत्सत् हरिः ओं तत्सत् हरिः ओं तत्सत्।